अस्याम् EPG संस्कृतपाठशालायां भवतां सर्वेषां स्वागतम्। मम नाम दीक्षितपुष्पा अस्ति। अहं शासकीयमहाविद्यालयस्य संस्कृतविभागतः सेवानिवृत्ता। इदानीं तद्धितविषये ये विशेषाः भवन्ति वेदे त उच्यन्ते। अष्टाध्याय्यां यानि सूत्राणि सन्ति वेदविषयकानि, तानि सूत्राणि वैदिकप्रक्रियायां यानि सन्ति असङ्कलितानि, तेषां तद्धितविषयकं सङ्कलनम् अत्र मया विहितं। तानि एव सूत्राणि तद्धितविषयकानि छन्दसि विशेषविधायकानि अत्र मया उच्यन्ते। आदौ भासंज्ञाविषयकम् उच्यते। यचिभम् इत्यनेन सूत्रेण यादौ अजादौ सर्वनामस्थानभिन्न स्वादौ प्रत्यये परतः पूर्वस्य भासंज्ञा भवति। यस्य भासंज्ञा भवति तत्कृते यत् कार्यं भवति तत् कार्यं भस्य इत्यधिकृत्य अष्टाध्याय्याः षष्ठाध्याये चतुर्थे पादे उक्तम्। अत्र को विशेषः भवति वेदे? नभोऽङ्गिरोममनुषां वत्युपसंख्यानम् इत्यनेन वार्तिकेन नभस् अंगिरस् मनुष् इत्येतेषां शब्दानां वति परतः भासंज्ञा भवति। भासंज्ञया पदसंज्ञा निरस्यते। पदसंज्ञायां निरस्तायां तत्र पदसंज्ञा विषयानि यानि कार्याणि भवन्ति ससजुषोरुः इत्यादीनि तानि कार्याणि न भवन्ति। अतः नभसा तुल्यं नभस्वत्। अत्र भासंज्ञायां सत्यां नभस् इत्यस्य सकारस्य स्थाने ससजुषोरुः इत्यनेन रुत्वं न भवति। अन्यथा रुत्वं स्यात्, उत्वं स्यात्, गुणः स्यात्। तद्बाधनार्थम् अत्र पदसंज्ञां निषिध्य भासंज्ञा विधीयते। नभसा तुल्यं नभस्वत्, अंगिरा इव अंगिरस्वत्, अथ च मनुरिव मनुष्वत्। सकारान्तत्वात् प्रसक्तं रुत्वम् अनया भासंज्ञया अत्र वार्यते। एवञ्च वृषं वस्वश्वयोः अनेन वार्तिकेन वृषन् इत्येतत् वस्वश्वयोः परतो भासंज्ञं भवति छन्दसि विषये। वर्षुकं वसु यस्य सः वृषणवसुः, वृषा अश्वो यस्य असौ वृषणश्वः। अत्र अंतर्वर्तनीं विभक्तिम् आश्रित्य पदत्वे सति न लोपः प्राप्तः, स च न लोपः भत्वाद् वार्यते। अतएव पदान्तस्य इति णत्वनिषेधोऽपि न भवति। तेन वृषणवसुः इत्यत्र न लोपो न भवति, णत्वं च भवति। यदि पदसंज्ञा स्यात् तदा न लोपः स्यात्। तद्वारणाय अत्र पदसंज्ञा वार्यते, भासंज्ञा च क्रियते। एवञ्च अयस्मयादीनि छन्दसि इत्यनेन सूत्रेण अयस्मयादीनि शब्दरूपाणि छन्दसि विषये साधूनि भवन्ति। अयस्मयं वर्म, अयस्मयानि पात्राणि। अत्रापि इदानीं तद्धितप्रत्यये परतः वेदे विशेषकार्याणि उच्यन्ते। मंत्रे सोमाश्वेन्द्रिय विश्वदेव्यस्य मतौ। मंत्र विषये सोम अश्व इंद्रिय विश्वदेव्य इत्येतेषां मतु प्रत्यये परतो दीर्घो भवति। सोमावती, अश्वावती, इंद्रियावती, विश्वदेव्यावती। अथ च रयेर्मतौ बहुलम् इत्यनेन वार्तिकेन रयि शब्दस्य मतुपि संप्रसारणं भवति छन्दसि। तर्हि रयि इत्यस्मात् मतु प्रत्यये परतः संप्रसारणे कृते रेवान् इति प्रयोगः सिद्ध्यति। बहुलग्रहणात् संप्रसारणाभावे वत्वाभावे च रयिमान् इत्यपि सिद्ध्यति। छन्दसीरः इत्यनेन वत्वं प्राप्नोति, रयेर्मतौ बहुलम् इत्यनेन संप्रसारणं प्राप्नोति। बहुलग्रहणात् उभयं न भवति, तेन रयिमान् इत्यपि प्रयोगः सिद्ध्यति। रेवान् इति रयिमान् इति च।
अष्टाध्याय्यां षष्ठाध्याये चतुर्थे पादे तुरिष्ठे मेयस्सु इत्यतः आरभ्य इष्ठे मेयस्सु प्रत्ययेषु परतः प्रकृत्यादेशाः विधीयन्ते। ते प्रकृत्यादेशाः सिद्धान्तकौमुद्यां व्याख्याताः। छन्दसि विषये यो भवति आदेशः स अत्र उच्यते। विभाषर्जोश्छन्दसि ऋजु इत्येतस्य ऋतस्थाने विभाषा रेफ आदेशो विधीयते। इष्ठे मेयस्सु परतः रजिष्ठमनुनेषि पंथां त्वं ऋजिष्ठः। यदा रेफादेशो भवति तदा रजिष्ठं, यदा रेफादेशो ऋकारस्य स्थाने न भवति तदा ऋजिष्ठम् इति। ऋत्व वास्त्व्य वास्त्व माध्वी हिरण्ययानि छन्दसि इत्येतानि छन्दसि विषये निपात्यन्ते। ऋतौ भवं ऋत्व्यम् इत्येतानि शब्दरूपाणि छन्दसि विषये निपात्यन्ते। अष्टाध्याय्याः अष्टमाध्याये द्वितीये पादे मादुपधायाश्च मतोर्वो अयवादिभ्यः इत्यस्माद् आरभ्य मतोर्वत्वं विधीयते। तत्रैव आगमाः अपि विधीयन्ते। तस्मिन्नेव प्रकरणे इमानि सूत्राणि संयोज्य पठनीयानि। छन्दसीरः इति। छन्दसीरः छन्दसि विषये इवर्णान्ताद् रेफान्ताच्च उत्तरस्य मतोर् स्थाने वकारः भवति। मतोर्वत्वं भवति। इवर्णान्तात् तावत् त्रिवती याज्यानुवाक्या भवति। अधिपतिवतीर्जुहोति। अत्र इवर्णान्तात् परस्य मतो स्थाने वकारः। रेफान्तात् तावत् गीर्वान् इति। गीर्वान्, धूर्वान्, आशीर्वान् इत्यादयः शब्दाः सिद्ध्यन्ति। अत्र रेफात् उत्तरस्य मतोः वत्वं विधीयते। अनोरुठ् इति सूत्रम्। अन्नन्ताद् उत्तरस्य मतोर् नुजागमो भवति छन्दसि विषये। अक्षन् इति अन्नन्तं प्रातिपदिकं। तस्मात् उत्तरस्य मतोर् वत्वम् अनेन विधीयते। अक्षणवन्तः कर्णवन्तः सखायः अस्थन्वन्तं यदनस्था बिभर्ति। अक्षणवता लाङ्गलेन शीर्षणवती मूर्धन्वती। अत्र अक्षन् इति शीर्षन् इति अस्थन् इति मूर्धन् इति अन्नन्त शब्दाः। एभ्यः उत्तरस्य मतोः नुजागमो अत्र विधीयते छन्दसि विषये। अग्रे सूत्रं वर्तते नाद्घस्य। नकारान्तात् उत्तरस्य घसंज्ञकस्य नुजागमो भवति छन्दसि विषये। तरप्तम्पौ घः इत्यनेन तरप्तम्पोः घसंज्ञा भवति। तत्र घसंज्ञकस्य नुजागमो भवति अनेन सूत्रेण नाद्घस्य इत्यनेन। सुपथिन्तरः दस्युहन्तमः इत्यत्र वार्तिकं वर्तते भूरि दावनस्तुज वक्तव्यः। अनेन तुजागमः क्रियते भूरि दावत्तरः। ईद् रथिनः। रथिनः ईकारान्तादेशो भवति घे परतः रथीतरः इति। इदानीं शैशिके अर्थे छन्दसि प्रत्ययाः उच्यन्ते। अष्टाध्याय्यां वर्षाभ्यष्ठक् इत्यनेन कालवाचिनो वर्षा शब्दात् ठक् प्रत्ययो विधीयते। शैशिकः तद अपवाद सूत्राणि इमानि उच्यन्ते वेदविषये। छन्दसि ठञ् वर्षा शब्दात् छन्दसि विषये ठञ् प्रत्ययो भवति। शैशिकः ठकोपवादः। ठक् ठञ्योर्मध्ये स्वरे भेदः। नभश्च नभस्यश्च वार्षिका ऋतु। नभश्च नभस्यश्च वार्षिकौ ऋतु। अत्र वर्षा शब्दात् ठञ् प्रत्ययो भवति वेदे। यित्वात् यिनित्यादिर्नित्यम् इत्यनेन आद्युदात्तः। वसन्ताच्च वसंत शब्दात् छन्दसि विषये ठञ् प्रत्ययो भवति शैशिकः ऋत्वनोपवादः। मधुश्च माधवश्च वासन्तिका ऋतु। अत्र वसंत शब्दात् ठञ् प्रत्यये वासन्तिकः इत्ययं शब्दः आद्युदात्तः सिद्ध्यति। हेमन्ताच्च हेमन्त शब्दात् छन्दसि विषये ठञ् प्रत्ययो भवति शैशिकः ऋत्वनोपवादः। सहश्च सहस्यश्च हेमन्तिका ऋतु। अत्रापि ठञ् प्रत्यये आद्युदात्तः सिद्ध्यति शब्दः। अग्रे विकारावयवयोरथयो छन्दसि प्रत्ययाः उच्यन्ते। द्व्यचश्छन्दसि
असंज्ञायां तिलयवाभ्याम इत्यनेन सूत्रेण तिलयव शब्दाभ्याम असंज्ञा विषये मयक् प्रत्ययो विहितः विकारे अवयवे च अर्थे तिलमयं यवमयम् इति। स च प्रत्ययः छन्दसि अप्राप्तः द्वच प्रातिपदिकाद् विधीयते। यस्य पर्णमयी जुहुर्भवति, दर्भमयं वासो भवति, शर्मयं बर्हिर्भवति। अत्र द्वच प्रातिपदिकात् मयक् प्रत्ययो विधीयते छन्दसि विषये। अग्रे नोत्वर्ध बिल्बात् उत्वतः प्रातिपदिकात् वर्ध्र बिल्ब शब्दाभ्यां च मयक् प्रत्ययो न भवति। द्वचश्छन्दसि इति प्राप्तः प्रतिषिध्यते। मौञ्जं शिक्यं गार्मुतं चरुं वार्ध्री बालप्रग्रथिता भवति। बैल्बो ब्रह्मवर्चस कामेन कार्यः। अत्र पूर्वसूत्रेण द्वच प्रातिपदिकात् प्राप्तः मयक् प्रत्ययः प्रतिषिध्यते इति। धश्छन्दसि लोके सभाया यः इत्यनेन सभा शब्दात् यः प्रत्ययो भवति तत्र साधु इत्येतस्मिन् अर्थे। यतोपवादः सभायां साधु सभ्यः तस्यापवादः छन्दसि विषये सभा शब्दात् ढ प्रत्ययो भवति तत्र साधु इत्येतस्मिन् विषये। लोके सभायां साधु सभ्यः छन्दसि सभेयो युवास्य यजमानस्य वीरो जायताम्। सभेयः इति ढ प्रत्ययोपि वेदे सभा शब्दात् भवति तत्र साधु इत्येतस्मिन् अर्थे। अष्टाध्याय्याः चतुर्थे अध्याये चतुर्थे पादे भवे छन्दसि सप्तमी समर्थात् भव इत्येतस्मिन् अर्थे छन्दसि विषये यत् प्रत्ययो भवति तत्र भवः अनादीनां घादीनां चापवादः। नमो मेध्याय च विद्युत्याय च नमः। आपाद परिसमाप्ते छन्दोधिकारः भवति। अतः इमानि सूत्राणि यानि भवेर्थे उच्यन्ते तानि सर्वाणि सूत्राणि छन्दसि विषये एव प्रवर्तन्ते। पाथो नदीभ्यां द्यण् पाथ शब्दात् नदी शब्दाच्च द्यण् प्रत्ययो भवति तत्र भवः इत्येतस्मिन् अर्थे। पाथसि भवः पाथ्यो वृष चनो दधीत नाद्यो गिरो मे पाथोन्तरिक्षम् इति पाथ शब्दात् नदी शब्दाच्च द्यण् प्रत्ययः वेदे विशेषेण उच्यते। वेशंत हिमवद्भ्याम् अण् वेशंत शब्दात् हिमवत् शब्दाच्च अण् प्रत्ययो भवति तत्र भवः इत्येतस्मिन् अर्थे यतोपवादः। वैशन्तीभ्यः स्वाहा हैमवतीभ्यः स्वाहा इति। स्रोतसो विभाषा द्यद्यौ स्रोतशब्दात् विभाषा द्यद्य इत्येतौ प्रत्ययौ भवतः तत्र भवः इत्येतस्मिन् विषये यतोपवादः। स्रोतसि भवः श्रोत्यः स्रोतस्यः द्यद्य इत्येतयोर्मध्ये स्वरे विशेषः वर्तते। एकत्र द्यत् प्रत्यये तित्स्वरितम् इति स्वरः। सगर्भ सयूथ सनुत शब्देभ्यो यन् प्रत्ययो भवति। सगर्भ सयूथ सनुत इत्येतेभ्यः शब्देभ्यः यन् प्रत्ययो भवति तत्र भवः इत्येतस्मिन् अर्थे छन्दसि विषये। अनुभ्राता सगर्भ्यः अनुसखा सयूथ्यः योनः सनुत्यः सर्वत्र समानस्य छन्दस् इत्यनेन सूत्रेण समानस्य स्थाने सभावो भवति। तुग्रात् घन् तुग्र शब्दात् घन् प्रत्ययो भवति तत्र भवः इत्येतस्मिन् विषये यतोपवादः। त्वमग्ने वृषभस्तुग्रियाणाम् अग्राद् यत् अग्र शब्दात् यत् प्रत्ययो भवति तत्र भवः इत्येतस्मिन् विषये। अग्रे भवम् अग्र्यम् इति। घच्छौ च अग्र शब्दात् यत् घच्छौ च प्रत्ययाः भवन्ति। अग्र्यम् अग्रियम् अग्रीयम् इति त्रीणि रूपाणि सिद्ध्यन्ति। अग्र्यम् इति यत् प्रत्यये अग्रियम् इति घ प्रत्यये अग्रीयम् इति छ प्रत्यये। समुद्राभ्रात् घः समुद्र शब्दात् अभ्र शब्दाच्च घ प्रत्ययो भवति तत्र भवः इत्येतस्मिन्नर्थे छन्दसि विषये। समुद्रे भवः समुद्रियः समुद्रिया नदीनाम् अभ्रियश्चेव घोषाः इति। इतः भवः इति अर्थः निवृत्तः। अग्रे अर्थाः उच्यन्ते। बर्हिषि दत्तं भवः इत्यर्थः निवृत्तः दत्तम् इति अर्थः अत्र उच्यते। बर्हि शब्दात् सप्तमी समर्थात् दत्तम् इत्येतस्मिन् अर्थे यत् प्रत्ययो भवति। बर्हिष्येषु
निधिषु प्रियेषु। अत दत्तम् इत्येतस्मिन् अर्थे यत् प्रत्ययो भवति बर्हिष् इत्येतस्मात् प्रातिपदिकात्। दूतस्य भागकर्मणि, दूत शब्दात् षष्ठी समर्थात् भागे कर्मणि च अभिधेये यत् प्रत्ययो भवति। भागोंशः कर्मक्रिया। यदग्ने यासि दूत्यं, दूतभागः दूतकर्म वा। रक्षो यातूनां हननि, रक्षः शब्दात् यातु शब्दाच्च हननि इत्येतस्मिन् अर्थे यत् प्रत्ययो भवति। हन्यते अनया इति हननि। यावां मित्रा वरुणौ रक्षस्या तनूः, रक्षसां हननि। यातव्या यातूनां हननि। रेवती जगति हविष्याभ्यः प्रशस्ते, रेवती जगति हविष्य इत्येतेभ्यः प्रातिपदिकेभ्यः प्रशंसने वाच्ये यत् प्रत्ययो भवति। रेवत्यादीनां प्रशंसनं रेवत्यं, जगति शब्दात् जगत्यं, हविष्य शब्दात् रेवती जगति हविष्याभ्यः प्रशस्ये। रेवती शब्दात् जगति शब्दात् हविष्या शब्दाच्च प्रशस्ये अर्थे यत् प्रत्ययो भवति। रेवत्यादीनां प्रशंसनं रेवत्यं, जगति शब्दात् जगत्यं, हविष्या शब्दात् हविष्यम् इति। असुरस्य स्वम्, असुर शब्दात् षष्ठी समर्थात् स्वम् इत्येतस्मिन् अर्थे यत् प्रत्ययो भवति। असुर्यं वा एतत् पात्र यत् कुलाल कृतं चक्रवृत्तं। मायायाम् अण्, असुर शब्दात् षष्ठी समर्थात् मायायाम् अण् प्रत्ययो भवति। अयम् अण् प्रत्ययः यतोपवादः। आसुरी माया स्वधया कृतासि, तद्वासानाम् उपधानो मंत्र इतिष्टकासु लुक्चमतोः। मतुबन्तात् प्रातिपदिकात् प्रथमा समर्थात् आसाम इति षष्ठ्यर्थे यत् प्रत्ययो भवति। यत् प्रथमा समर्थम उपधानो मंत्रश्चेत् स भवति। यत् तदासाम इति निर्दिष्टम् इष्टकाश्चेत् ता भवन्ति। वर्चस्वाना उपधान मंत्र आसाम इष्टकानाम् इति विगृह्य यति विहिते मतोर्लुकि कृते वर्चस्या उपदधाति। तेजस्वान् तेजस्या उपदधाति। पयस्वान् पयस्याः रेतस्वान् रेतस्याः इति। अश्विमान् अण्, अश्विमत् शब्दात् अण् प्रत्ययो भवति। यतोपवादः। आश्विनीरुपदधाति। वयस्यासु मूर्धनो मतुप्। यस्मिन् मन्त्रे वयः शब्दो मूर्धन शब्दश्च विद्यते सः वयस्वानपि भवति मूर्धन्वानपि। वयस्वान् उपधानो मंत्रो यासां ताः वयस्याः तासु अभिधेयासु मूर्धनो मतुप् प्रत्ययो भवति। मूर्धा वयः प्रजापतिश्छन्दः। मत्वर्थे मास तन्वोः, यस्मिन् अर्थे मतुप् विधीयते तस्मिंश्छन्दस् विषये यत् प्रत्ययो भवति मास तन्वोः प्रत्ययार्थ विशेषणयोः। नभांसि विद्यन्ते यस्मिन् मासे नभस्यः मासः, सहस्यः तपस्यः मधव्यः इत्यादीनि सिद्ध्यन्ति। तन्वां खल्वपि। ओजो अस्यां विद्यते ओजस्या तनूः, रक्षस्या तनूः। मधोर्यच, मधु शब्दात् मत्वर्थे यः प्रत्ययो भवति चकाराद् यच्च। माधवः मधव्यः मधुः, माधवा मधव्या मधुः तनूः। ओजसो हनि यत्खौ, ओजस् शब्दात् यत्खौ प्रत्ययौ भवतः अहनि अभिधेये। ओजस्यम् अहः, ओजस्यम् अहः, ओजसीनम् अहः इति। वेशो यश आदेर् भगाद् यल्। वेशो विद्यते यस्य सः वेशो भग्यः, यशो विद्यते यस्य सः यशो भग्यः, वेश इति बलम् उच्यते। खच, वेशो यश आदेर् भगन्तात् प्रातिपदिकात् मत्वर्थे खः प्रत्ययो भवति चकाराद् यत्। वेशो भगीनः, वेशो भग्यः, यशो भगीनः, यशो भग्यः। पूर्वैः कृतमिनयौ च, मत्वर्थे इति निवृत्तं। पूर्वशब्दात् तृतीया समर्थात् कृतम् इत्येतस्मिन् अर्थे इन य इत्येतौ प्रत्ययो भवतः चकारात् खच। गंभीरेभिः पतिभिः पूर्विणेभिः पूर्वैः पूर्वीणैः इति। अद्भिः संस्कृतम्। अपशब्दात् तृतीया समर्थात् संस्कृतम् इत्येतस्मिन् अर्थे यत् प्रत्ययो भवति। यस्येदम् अप्यं हविः, अप्यं हविः इति अद्भिः संस्कृतम् इति। सहस्रेण संमितौ घः। सहस्र शब्दात् तृतीया समर्थात् संमितौ इत्येतस्मिन् अर्थे घः प्रत्ययो भवति छन्दसि विषये। संमितस्तुल्यः सदृशः। अयम् अग्निः सहस्रियः।
अयम अग्नि सहस्रियः सहस्रेण तुल्यः इत्यर्थः। मतौ च मत्यर्थे च सहस्र शब्दात् घ प्रत्ययो भवति। सहस्रम अस्य विद्यते सहस्रियः। सोममर्हति यः सोम शब्दात् द्वितीया समर्थात् अर्हति इत्येतस्मिन् अर्थे यः प्रत्ययो भवति। सोममर्हन्ति सौम्याः ब्राह्मणाः। मये च सोम शब्दात् मयदर्थे यः प्रत्ययो भवति। पिबाति सौम्यं मधु सोममयम् इत्यर्थः। मधोः मधु शब्दात् मयदर्थे यत् प्रत्ययो भवति। यः प्रत्ययो निवृत्तः यत् प्रत्ययो अत्र विधीयते। मधव्यान् स्तोकान् मधुमयान् इत्यर्थः। वसो समूहे च वसु शब्दात् समूहे वाच्ये यत् प्रत्ययो भवति। चकारात् मयदर्थे च वसव्यः समूहः इति। नक्षत्रात् घः नक्षत्र शब्दात् घ प्रत्ययो भवति स्वार्थे। नक्षत्रियेभ्यः स्वाहा इति। सर्वदेव शब्दाभ्यां तातिल प्रत्ययो भवति छन्दस्य विषये स्वार्थिकः। सर्वतातिं देवतातिम् इति। शिव शमरिष्टस्य करे। शिवादिभ्यः प्रातिपदिकेभ्यः षष्ठी समर्थेभ्यः करे इत्येतस्मिन् अर्थे तातिल प्रत्ययो भवति। शिवं करोति शिवतातिः एवं शन्तातिः अरिष्टतातिः इति। अस्य अधिकारस्य छन्दोधिकारस्य अन्तिमं सूत्रं वर्तते भावे च। भावे चार्थे छन्दस्य विषये तातिल प्रत्ययो भवति शिवादिभ्यः प्रातिपदिकेभ्यः। शिवस्य भावः शिवतातिः शन्तातिः अरिष्टतातिः इति च। इति चतुर्थाध्यायस्य चतुर्थपादस्य छन्दोधिकारे ये प्रत्ययाः उक्ताः तेषां व्याख्यानं कृतम्। अग्रे पंचमाध्यायस्य ये प्रत्ययाः सन्ति छान्दसाः त उच्यन्ते। सप्तनोय छन्दसि। सप्तन शब्दात् छन्दस विषये अय् प्रत्ययो भवति वर्गेभिधेये। सप्त साप्तानि असृजत् इति अय्। छन्दसि च प्रातिपदिकमात्रात् छन्दस विषये तद् अर्हति इत्येतस्मिन् अर्थे यत् प्रत्ययो भवति। अयं प्रत्ययः ठयादीनाम् अपवादः। उदक्यावृत्तयः यूप्यः पलाशः गर्त्योदेशः। वत्सरान्तात् छन्दसि। वत्सरान्तात् प्रातिपदिकात् निर्वृत्तादिषु अर्थेषु छन्दसि विषये छ प्रत्ययो भवति। ठयोपवादः। इदवत्सरीयः इदावत्सरीयः। इदवत्सर इदावत्सर शब्दौ पंचवर्षे युगे द्वयोर्वर्षयोः संज्ञा। अग्रे सूत्रं वर्तते संपरिपूर्वात् खच। संपरिपूर्वात् वत्सरान्तात् प्रातिपदिकात् छन्दस विषये निर्वृत्तादिषु अर्थेषु ख प्रत्ययो भवति। चकारात् छश्च भवति। संवत्सरीणाः परिवत्सरीणं संवत्सरीया परिवत्सरीया इति। छन्दसि घस् ऋतुशब्दात् तदस्य प्राप्तम् इत्यस्मिन् अर्थे छन्दसि विषये घस् प्रत्ययो भवति। अनोपवादः। अयं ते योनिर्ऋत्वियः। घस् इत्ययं प्रत्ययः सित् अस्ति, अतः सिति च इत्यनेन पूर्वस्य पदसंज्ञा भवति। पदसंज्ञया भत्वे निरस्ते ओर् गुणः इति गुणाभावे यण् भवति। ऋतुशब्दात् घस् प्रत्यये घ इत्यस्य स्थाने इय इति अयम् आदेशो भवति। घस् प्रत्यये सकारस्य इत्संज्ञा भवति। सकारस्य इत्संज्ञायां सिति च इत्यनेन सूत्रेण पूर्वस्य भसंज्ञा निरस्यते, पदसंज्ञा भवति। पदसंज्ञायां भसंज्ञा कार्यं न भवति, अतः घस् प्रत्यये अजादित्वात् या भसंज्ञा प्राप्ता सा पदसंज्ञया बाध्यते। बाधनात् ओर् गुणः इति यो गुणः प्राप्नोति सोऽपि बाध्यते। ऋतुशब्दस्य गुणाभावे यणादेशो भवति, तेन ऋतु इय इत्यत्र ऋत्वियः इति प्रयोगः सिद्ध्यति। सिति च इत्यनेन पदसंज्ञया भत्वस्य निषिद्धत्वात्। उपसर्गात् छन्दसि धात्वर्थे। उपसर्गात् ससाधने धात्वर्थे वर्तमानात् स्वार्थे वति प्रत्ययो भवति छन्दसि विषये। यदुद्वतो निवतो यासि बप्सत् उद्गतानि निगतानि च। थच्च छन्दसि। नान्ताद् असंख्यादेः परस्य डटश्छन्दसि विषये थजागमो भवति। चकारात् पक्षे मदपि भवति। पौर्णमयानि पञ्चथानि भवन्ति। पञ्चथः सप्तथः मट् भवति। पंचमम् इन्द्रियस्य अपाक्रामत् इति।
बहुलं छन्दसि, छन्दसि विषये बहुलं विनिः प्रत्ययो भवति मत्वर्थे। अग्ने तेजस्विन् न भवति सूर्यो वर्चस्वान्। तयोर्दार्हिलौ च छन्दसि। तयोरिति प्रातिपदिकनिर्देशः। तयोरिदमः तदश्च यथासङ्ख्यं दार्हिलौ प्रत्ययौ भवतश्छन्दसि विषये। इदा हि व उपस्तुतिम् इदं तर्हि चकारात् यथा प्राप्तं च इदानीं तदानीम् इत्यपि। था हेतौ च छन्दसि। किं शब्दात् हेतौ वर्तमानात् था प्रत्ययो भवति। चकारात् प्रकारवचने छन्दसि विषये। हेतौ तावत् कथाग्रामं न पृच्छसि। कथा इति केन हेतुना। कथाग्रामं न पृच्छसि केन हेतुना ग्रामं न पृच्छसि इत्यर्थः। प्रकारवचने कथादेवा आसन् पुराविदः। पश्च पश्चाच्च छन्दसि। सूत्रं वर्तते पश्चादिति। तदनन्तरम् इदं सूत्रं वर्तते पश्च पश्चाच्च छन्दसि। अतः पश्चात् इति सूत्रानन्तरम् एव इदं सूत्रमपि संयोजनीयम्। पश्चात् इत्ययं शब्दो निपात्यते। एतदनन्तरम् इदं सूत्रं संयोजनीयं। पश्च पश्चात् शब्दौ निपात्येते छन्दसि विषये अस्तातेरर्थे। लोके पश्चात् इत्ययं शब्दः वेदे पश्च पश्चात् इत्येतौ शब्दौ निपातनात् भवतः। पुरो व्याघ्रो जायते पश्च सिंहः, पश्चात् सिंहः पश्चात् सिंहः इति। लोके पश्चात् इति वेदे पश्च इति पश्चाचेति। प्रत्न पूर्व विश्वे मात्थाल् छन्दसि। प्रत्न पूर्व विश्व इम इत्येतेभ्यः प्रातिपदिकेभ्यः इवार्थे थाल् प्रत्ययो भवति छन्दसि विषये। तं प्रत्नथा पूर्वथा विश्वथा इमथा इति। अमुच छन्दसि किमेत्तिङ् अव्ययात् अद्रव्यप्रकर्षे अमु प्रत्ययो भवति छन्दसि विषये चकारात् आमुच। प्रतरं न आयुः प्रतरां नय स्वरादिषु अम् आम् इति पठ्यते। तस्मात् तदन्तस्य अव्ययत्वम् अत्र भवति। वृगज्येष्ठाभ्यां तिल् तातिलौ च छन्दसि प्रशंसायाम् इत्येव छन्दसि विषये। इमौ प्रत्ययौ रूपप्रत्ययस्य अपवादौ। वृकतिः ज्येष्ठतातिः इति इमे प्रत्ययाः विशेषेण तद्धिते उक्ताः छन्दसि। इदानीं संक्षिप्यते। सिद्धान्तकौमुद्याः तद्धितप्रकरणे यानि सूत्राणि न व्याख्यातानि वेदविषयकानि तानि सूत्राणि अस्मिन् प्रकरणे व्याख्यातानि मया। अत्र आदौ वेदविषये भासंज्ञा विवेचिता। पदसंज्ञां प्रबाध्य भासंज्ञा भवति येषां शब्दानां तत्र पदविषयकानि ऋत्वादीनि कार्याणि न भवन्ति तानि उक्तानि। अग्रे छन्दसि विषये तद्धितप्रत्यये परतः यानि कार्याणि विशेषेण भवन्ति दीर्घादीनि तानि कार्याणि उक्तानि। अथ च भवे च छन्दसि इत्यतः आरभ्य चतुर्थाध्यायस्य चतुर्थे पादे यश्छन्दोधिकारः उक्तः तस्य सर्वाणि सूत्राणि अत्र व्याख्यातानि। तदनन्तरं पंचमाध्याये यानि सूत्राणि सन्ति तान्यपि व्याख्यातानि। इत्थञ्च तद्धितस्य सर्वो भागः परिपूर्णतां यातः। अन्ते इदं मया पुनरुच्यते यत् सिद्धान्तकौमुद्याः भागद्वयं वर्तते। तत्र भागद्वयं कृतं नासीत् तस्य किमपि प्रयोजनं तथापि कृतम्। अथ च लौकिकभागस्य अन्ते उक्तम् इत्थं लौकिकशब्दानां दिङ्मात्रमिह दर्शितम्। अनेन वचनेन प्रायेण सुकुमारमतीनां छात्राणां मनसि सन्देहो जायते, भ्रमो जायते यत् लौकिकशब्दाः भिन्नाः वैदिकशब्दाश्च भिन्नाः। यतः लौकिकभागानन्तरमेव वैदिकप्रक्रिया इति नाम्ना 8 अध्यायाः कृताः। वस्तुतः वैदिकप्रक्रिया इति नाम एव असङ्गतं वर्तते। वैदिकशब्दानां कृते नास्ति काचन पृथक् प्रक्रिया। या प्रक्रिया वर्तते लौकिकशब्दानां कृते तयैव सर्वे वैदिकशब्दाः अपि सिद्ध्यन्ति।
न वर्तते लौकिकवैदिकशब्दयोर्मध्ये कश्चन विभागः। अयमस्ति विशेषः यत् केचन शब्दाः सन्ति तादृशाः, केचन प्रत्ययाः सन्ति तादृशाः, ये वेदे एव प्रयुज्यन्ते न लोके, किन्तु लोके ये शब्दाः सन्ति ते सर्वे वेदे प्रयुज्यन्ते, ये लौकिकाः ते सर्वे वैदिकाः। अतः यथा विभागाः कृताः सिद्धान्तकौमुदी मध्ये तथैव मया येषां वैदिकसूत्राणां विभागः कृतः। तदनुसारेण तिङन्तं कृदन्तं सुबन्तं तद्धितं स्त्रीप्रत्ययः कारकं समासाः इत्येवं विभागाः मया कृताः। इमे विभागाः तत्र वैदिकप्रक्रिया मध्ये न सन्ति। तत्र प्रथम अध्यायस्य यानि सूत्राणि सन्ति वेदविषयकानि तानि प्रथम अध्याये सङ्कलितानि, द्वितीयाध्यायस्य यानि सूत्राणि सन्ति तानि द्वितीयाध्याये सङ्कलितानि, एवं कृत्वा 8 अध्यायाः तत्र कृताः। तत्र नास्ति कश्चन विषयविभागः। अतः तानि सूत्राणि तत्र वैदिकप्रक्रिया मध्ये अकिञ्चित्कराणि इव तिष्ठन्ति। तेषां सूत्राणाम् अत्र विषयविभागो मया विहितः, यतः नास्ति कश्चन अन्यः उपायः सिद्धान्तकौमुद्याः अध्येतॄणां कृते। ये अष्टाध्यायीक्रमेण अधीयते तेषां कृते नास्ति क्लेशलेशोऽपि, यतः तानि सूत्राणि वेदविषयकानि लौकिकसूत्राणां मध्ये एव अनुवृत्तिक्रमेण आगच्छन्ति। यत्र अतोभिस् ऐस् इति पठ्यते तत्रैव बहुलं छन्दस् इति पठ्यते, यत्र अधिप्रवृत्तिभ्यः शपः इति पठ्यते तत्रैव बहुलं छन्दस् इति पठ्यते। अतः तत्र नास्ति क्लेशलेशोऽपि। किन्तु ये सिद्धान्तकौमुदीं पठन्ति तेषां कृते वस्तुतः महान् क्लेशो वर्तते, यतः यानि सूत्राणि वर्तन्ते वैदिकप्रक्रिया मध्ये तत्र नास्ति अनुवृत्तिक्रमः अथ च नास्ति कश्चन प्रक्रियाक्रमः। अनुवृत्तिकृते नास्ति काचन सामग्री तत्र, अथ च प्रक्रिया सर्वा उक्ता लौकिकशब्दानां सिद्धिमध्ये। अत्र नास्ति प्रक्रिया कृते एकमपि सूत्रम्, अतः सर्वेषां सूत्राणां कर्तुम् अत्र न शक्यते। अतः छात्राः वैदिकप्रक्रियां परित्यज्य व्याकरणं पठितुम् उद्यताः भवन्ति। इमानि यानि व्याख्यानानि 8 व्याख्यानि मया कृतानि, एभिः व्याख्यानैः अवश्यमेव भविष्यति सौकर्यं। तेषां लाभाय भविष्यन्ति इमानि व्याख्यानि इत्युक्त्वा अहं विरमामि। पाणिनये नमः।